मत्स्यपुराणम् षण्णवतितमोऽध्यायः। सर्वफलत्यागमाहात्म्यम्। नन्दिकेश्वर उवाच फलत्यागस्य माहात्म्यं यद्भवेत् शृणु नारद। यदक्षयं परं लोके सर्वकामफलप्रदम्। मार्गशीर्षे शुभे मासे तृतीयायां मुनिव्रतम्। द्वादश्यामथवाष्टम्यां चतुर्दश्यामथापि वा आरभेत् शुक्लपक्षस्य कृत्वा ब्राह्मणवाचनम्। अन्येष्वपि मासेषु पुण्येषु मुनिसत्तमा सदक्षिणं पायसेन भोजयेच्छक्तितो द्विजान्। अष्टादशानां धान्यानाम् अन्यच्च फलमूलकम् वर्जयेत् अब्दमेकं तु ऋते औषधकारणम्। सवृषं काञ्चनं रुद्धं धर्मराजं च कारयेत्। कूष्माण्डं मातुलिङ्गं च वार्ताकम्पनसंस्थता आम्रातकं कपित्तानि कलिङ्गम् अथवालुकम्। श्रीफलाश्वत्थबदरम् जम्बीरं कदलीफलम् काश्मरं दाडिमं शक्त्या कालधौतानि षोडश। मूलकामलकं जम्बो तिन्तिडीकरमर्दकम् कङ्कोलैलाकतुण्डीर करीरकुटजं शमी। औदुम्बरं नारिकेलं द्राक्षात् बृहतीद्वयम्। रौप्याणि कारयेच्छक्त्या फलानि इमानि षोडश। ताम्रं तालफलं कुर्यात् अगस्त्यफलमेव च। पिण्डारकाश्मरीयफलं तथा शूरणकन्दकम्। रक्तालुकाकन्दकं च कनकाह्वं च चिर्भिटम्। चित्रवल्लीफलं तद्वत् कूटशाल्मलेजं फलम्। आम्रनिष्पावमधुका वटमुद्गपटोलकम्। ताम्राणि षोडशैतानि कारयेच्छक्तितो नरः। उदकुम्भद्वयं कुर्यात् धान्योपरि सवस्त्रकम्। ततश्च कारयेच्छय्यां यथोपरि सुवाससि। भक्ष्यपात्रत्रयोपेतं यमरुद्रवृषान्वितं। धेन्वा सहैव शान्तय विप्रायाथ कुटुम्बिने। सपत्नीकाय सम्पूज्ये पुण्येऽग्नि विनिवेदयेत्। यथा फलेषु सर्वेषु वसन्त्यमरकोटयः तथा सर्वफलत्यागव्रताद्भक्तिशिवेस्तु मे। यथा शिवश्च धर्मश्च सदानन्तफलप्रदो तद्युक्तफलदानेन तौ स्यात् तामे वरप्रदो। यथा फलान्यनन्तानि शिवभक्तेषु सर्वदा तथानन्तफलवाप्तिरस्तु जन्मनि जन्मनि। यथा भेदं न पश्यामि शिवविष्णुर्कपद्मजान्
तथा ममास्तु विश्वात्मा शङ्करः शङ्करः सदा इति दत्त्वा च तत्सर्वम् अलङ्कृत्य च भूषणैः शक्तिश्चेच्चयनं दद्यात् सर्वोपस्करसंयुतम् अशक्तस्तु फलान्येव यथोक्तानि विधानतः ततोदकुम्भसंयुक्तौ शिवधर्मौ च काञ्चना विप्राय दत्त्वा भुञ्जीत वाग्यतस्तैलवर्जितम् अन्यान्यपि यथाशक्त्या भोजयेच्छक्तितो एतद्भागवतानां तु सौरवैष्णवयोगिनां शुभं सर्वफलत्यागव्रतं वेदविदो विदुः नारीभिश्च यथाशक्त्या कर्तव्यं द्विजपुङ्गव एतस्मान्ना परं किञ्चित् इह लोके परत्र च व्रतमस्ति मुनिश्रेष्ठ यदनन्तः फलप्रदम् सौवर्णारोप्यताम्रेषु यावन्तः परमाणवः भवन्ति चूर्ण्यमाणेषु फलेषु मुनिसत्तमा तावद्युगसहस्राणि रुद्रलोके महीयते एतत्समस्तकलुषापहरं जनानाम् आजीवनाय मनुजेषु च सर्वदा स्यात् जन्मान्तरेष्वपि न पुत्रवियोगदुःखम् आप्नोति धाम च पुरन्दरलोकजुष्टम् यो वा शृणोति पुरुषोऽल्पधनः पठेद्वा देवालयेषु भवनेषु च धार्मिकाणां पापैर्वियुक्तवपुरत्र पुरं मुरारेरानन्दकृत्पदमुपैति मुनीन्द्रसोऽपि आनन्दकृत्पदमुपैति मुनीन्द्रसोऽपि इति श्रीमत्सि महापुराणे तिलाचलकीर्तनं नाम 96तमोऽध्यायः।